अष्टाविंशस्तबकः रेणुकादिवर्णनं वसन्ततिलकावृत्त। अन्तर्वलक्ष्यपरिधिभ्रममादधानो भक्त्यस्य पूर्णतुहिनद्युतिमण्डलस्य हासः करोतु भवतां परमं प्रमोदं शुद्धान्तपङ्कजदृशः प्रमथेश्वरस्य। सम्मोहनानि तुहिनांशु कलाधरस्य सञ्जीवनानि सरसीरुहसायकस्य सन्दीपनानि विनतेषु जनेषु शक्तेः संहर्षणानि मम सन्तु शिवास्मितानि। पापानि मे हरतु काचन कृत्तशीर्षा माता पदाम्बुजभुजिष्य वितीर्णहर्षा या भक्तलोकवरदानविधौ विनिद्रा वासं कमण्डलुद्धुनि पुलिने करोति। षष्ठावतारजननावनिरेकवीरा भीमाधुनोतु दुरितानि गणाधिपस्य या भक्तरक्षणविधावति जागरूका पुण्ये कमण्डलुधुनी पुलिने चकास्ति। छेदाय चेद्गतरजा मुनिरादिदेशा चिच्छेद चेदुहगुणस्तनयः सवित्रीं दाह्यं शरीरमखिलप्रभुरीशशक्तिर्हृद्याविवेश च कथा परमाद्भुतेयम्। पुत्रः प्रियस्तव शिरः सहसा च कृत्ता च हर्षभरिता भवति न नत्ता नो तस्य पापमपि नो तव कानि हानि नाराशोऽस्य हा भुजभुवा मभवद्विपाकः। अम्बैव सासुरभिर्जरुणभूपतिर्यां वीर्याजहार स च भार्गव आजहार तस्याहतेः परगृहस्थितिरेव हेतुः गन्धर्वदर्शनकथा रिपुकल्पितैव। छिन्नानि नो कतिशरीरभृतां शिरांसि तत्पूज्यते जगति रैणुकमेव शीर्षं कृत्तः कळेवरवतां कतिनाभनो यो न चेतोऽधिनोति सुरभिर्मुगनाभिरेकः। प्राणा वसन्ति शिरसा रहिते शरीरे लीला सरोजति शिरस्तु करेस्य कृत्तं तन्निघ्नमेतदखिलं च धियैव धीराः पश्यन्तु नन्दनगरे तदिदं विचित्रम्। प्राणेश्वरी विधिपुरे लसतः पुरारे राङ्गीकरोतु शरणागतिमामम्बिका मे। लब्धं निपीय यदुरोरुहकुम्भदुग्धं सम्बद्धमूर्तिरभवत् कविचक्रवर्ती। अप्राप्य लोकरचनामनपातनेषु यस्त्रात्रयोऽपि पुरुषाः करुणाकटाक्षं नैवेशति किमपि सा जगदेकमाता भद्रा परा प्रकृतिरस्त्वद्घनाशिनीनः। नाराका प्रबोधशशिनो हृदयोदयस्य नौका विपज्जलनिधौ पततां जनानां वेदध्वजस्य ललिता त्रिरुचिः पताका काचिन्ममास्तु शरणं शिवमूलटीका। मौलो महेन्द्रसुदृशः सुमनोनिकाया संशोभिते सदसि मान्य इवाभिजातः रेणुश्च यच्चरणभूलभतेऽग्रपीठं त्राणाय सा भवतु भूतपतेर्वधूर्नः। अम्बा वृणोति परितोऽप्ययमन्धकारो नात्मानमेव मम किन्तु कुलं च देशं शीघ्रं मदीयहृदयोदयपर्वताग्रे श्रीमानुदेतु तव पादमयूखमाली। कष्टं धुनोतु मम पर्वतपुत्रिकायाः प्रत्यग्रपङ्करुहबान्धवकान्तिकान्तम्। अम्भोरुहासनमुखामरमौलिरत्न ज्योतिर्विशेषितगुणं चरणारविन्दम्। याशिञ्चितानि समरे गिरिशं जिगीषोः कामस्य हंसनिवहस्य निमन्त्रणानि धन्वन्तु मे विपदमद्रिकुमारिकायाः पादारविन्दकटकक्वणितानि तानि। यः सर्वलोकमथनं महिषं जिगाय यस्यैव कर्मदमनं च तदन्तकस्य नारीनराकृतिभृतो महःसस्तमङ्घ्रिं मञ्जीरनादमधुरं शरणं व्रजामि। आपन्महोग्रविशरासि निमग्नमेतं दीनं त्वदीयचरणं शरणं प्रपन्नम्। उद्धर्तुमम्ब करुणापरिपूर्णचेत्ते वित्तेशमित्रकुलनारि तवैव भारः। लोकाधिराज्ञिपतितं विपदन्धकूपे समृद्धदृष्टिमभितस्तिमिरच्छटाभिः मातः समुद्धर कृपाकलिते मृडानि पुत्रं करेण जगतामभयं करेण। अस्य त्वदीयपदपङ्कजकिङ्करस्य दुर्भाग्यपाकविफलीकृतपौरुषस्य प्राणेश्वरि प्रमथलोकपतेरुपायं वीक्षस्वतारणविधौ निपुणे त्वमेव। मृत्युञ्जयोरुमणिपीठतटी निषण्णे ताटङ्ककान्तिबहुलीकृतगण्डशोभे माणिक्यकङ्कणलसत्करवारिजाते जाते कुलाचलपते जहि पातकं नः। किं ते वपुर्जननि तप्तसुवर्णगौरं कौमारि मोहिनि किमिन्दुकलावलक्षम् पाकारि नीलमणिमेचककान्त्युताहो बन्धूकपुष्पकलिकारुचिवा स्मरामि। దశమహావిద్యాస్వరూపం 3 శ్లోకాలు ఇవి. त्वं सुन्दरी नृपतिजातिजितस्त्वमम्बा धूमावती त्वमजरे भुवनेश्वरी त्वं काली त्वमीश्वरि शुकार्भकधारिणी त्वं तारा त्वमाश्रितविपद्दलनासिधारा त्वं भैरवी भगवती बगलामुखी त्वं रामा च सा कमलकाननचारिणी त्वं कैलासवासि नयनामृतभानुरेखे को वेदते जननि जन्मवता विभूतिः। धुन्वन्तु सर्वविपदः सुकृतप्रियाणां धुन्वन्तु चाखिलसुखान्यघलालसानाम् आवर्य भूरि करुणं पुरजित्तरुण्या चित्तं वसन्ततिलकाः कविभर्तुरेताः। इति श्रीमहर्षिरमणभगवत्पादान्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतिमुनेः कृतउमासहस्रे 28 स्तबकः समाप्तः। समाप्तं 7मं शतकं। श्रीरमणार्पणमस्तु।